ओम नमः शिवाय। जिस घर में शिव का रुद्राभिषेक होता है वहाँ केवल जल नहीं बहता, वहाँ भीतर के दोष बहते हैं। यह कोई साधारण क्रिया नहीं। रुद्राभिषेक वह माध्यम है जिससे हम शिव को जल अर्पित नहीं करते, बल्कि स्वयं को समर्पित करते हैं। जब शिवलिंग पर गंगा जल, दूध या बिल्व पत्र चढ़ते हैं और साथ में ये पवित्र रुद्राभिषेक मंत्र गूंजते हैं, तब वह जल मंत्रबद्ध होकर रक्षा, शांति और कृपा का स्वरूप बन जाता है। पितृदोष, कुल बाधा, गृह क्लेश, मानसिक असंतुलन, इन सब का शमन तभी होता है जब जल के साथ श्रद्धा और मंत्र की शक्ति भी शिव तक पहुँचे। यदि प्रतिदिन यह मंत्र भाव से जपे जाएं, तो महादेव स्वयं आपके जीवन का रक्षा कवच बन जाते हैं। अब शांत मन से सुने रुद्राभिषेक मंत्र। ॐ गं गणपतये नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री सांब सदाशिवाय नमः। श्री शिव अभिषेक मंत्राः। पयः स्नानम्। ॐ पयः पृथिव्यां पय ओषधीखो पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तो मह्यं कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम्। भगवते श्री सांब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। दधिस्नानम्। ॐ दधिक्राव्णो अकारिखं जिष्णो रश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुं खितारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम्। भगवते श्री सांब सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। घृतस्नानम्। ॐ घृतं मिमिक्षे घृतमस्य जोनिघृते श्रेतो घृतं वस्य धाम अनुख्वधमावह मादयस्व स्वाहा कृतं वृषभवक्षे हव्यं नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि। स्नानार्थं प्रतिगृह्यताम्। भगवते श्री सांब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। मधुस्नानम्। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुङ्ग्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री सांब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। शर्करा स्नानम्। ॐ अपागुं रसमुद्वयसगुं सूर्ये सन्तगुं समाहितम्। अपागुं रसस्य यो रसस्तम्भो गृह्णाम्युत्तममुपयाम गृहीतो सेन्द्राय त्वाजुष्टं गृह्णाम्येखते योनिरिन्द्राय त्वाजुष्टतमम्। इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदाशिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तो पञ्चधासो देशे भवत्सरिता। पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां। भगवते श्री साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गन्धोदकस्नानम्। ॐ अगुंशुनाते अगुंशोः पृच्छतां परुखा परोः गन्धस्ते सोममवतु मदाय रसो अच्युतः। मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यतां। भगवते श्री साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गङ्गाजलसमं शुद्धोदकस्नानम्। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः शेतः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजाम अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः। शुद्धं यत्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यतां। भगवते श्री साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। महाभिषेकस्नानम्। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः। पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक। अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचीः परासो वा। असौ जस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः। जे चैन गुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहि। असौ जो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः। सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः। पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक। अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे। असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। जथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगद यक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचेः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगद यक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचेः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः। पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि। जथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक। अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः। जे चैन गुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे। असौ जो वसर्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो। बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयोखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचीः परासो वा असौ जस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुस्रताः सहस्रशो वैखागुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः। अथो ज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयोखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरिह विखमन्तः सदमित्वा हवामहे।